नमामि शिरसा देवं रुद्रं पशुपतिं स्थाणुं नीलकण्ठ मुमापतिं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कालकण्ठं कलामूर्तिं कालाग्निं कालनाशनं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तमक्षमालाधरं हरं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपदकारणं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषध्वजं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं। नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति सत्यं सत्यं वदाम्यहम्। शिवेशान महादेव वासुदेव सदाशिव कल्पायुर्देहि मे पूर्णं यावदायुररोगताम्।